श्रीमहादेवस्तोत्रम् बृहस्पतिरुवाच जय देवपरानन्द जयचित्सत्यविग्रह जय संसारलोकघ्न जयपापहरप्रभो जयपूर्णमहादेव जयदेवारिमर्दन जयकल्याणदेवेश जय त्रिपुरमर्दना जयाहङ्कारशत्रुघ्न जया जया जय जय वेदान्तसंवेद्य जय वाचामगोचरा जय रागहर श्रेष्ठ जय विद्वेष हराग्रज जय साम्ब सदाचार जय देव समाहिता जय ब्रह्मादिभिः पूज्य जय विष्णो परामृता जय विद्यामहेशान जय विद्याप्रदानिशम् जय सर्वाङ्गसम्पूर्णा नागाभरणभूषण जय ब्रह्मविदां प्राप्य जय भोगापवर्गदः जय कामहरप्राज्ञा जयकारुण्यविग्रह जय भस्ममहादेव जय भस्मावगुण्ठितः जय भस्मरतानां भस्मा पाशाभङ्गपरायण जय हृत्पङ्कजे नित्यं यतिभिः पूज्यविग्रह श्रीसूत उवाच इति स्तुत्वा महादेवं प्रणिपत्य बृहस्पतिः कृतार्थक्लेशनिर्मुक्तो भक्त्या परवशो भवेत् य इदं पठते नित्यं सन्ध्ययोरुभयोरपि भक्तिपाराङ्गतो भूत्वा परं ब्रह्माधिगच्छति गङ्गाप्रवाहवत्तस्य वाग्वीभूतिर्विचृम्बते बृहस्पतिसमोभुद्ध्या गुरुभक्त्या मया सम पुत्रार्तिलभते पुत्रान्कन्यार्थिकन्यकामिमात् ब्रह्मवर्चसकामस्तु तदाप्नोति न संशयः तस्माद्भवद्भिर्मुनयः सन्ध्ययोरुभयोरपि जप्यं स्तोत्रमिदं पुण्यं देवदेवस्य भक्तितः इति महादेवस्तोत्रम्